वयम् इदानीं तत्र वयम् आगतवन्तः। एतत् वयम् उक्तवन्तः तस्य इदम् इति आरम्भः करणीयः, तत् अभवत् वा? आरम्भः करणीयम्। अस्तु अस्तु। तस्य इदम् इति तत्र विषयः। तस्य उपगोः इदम् इति तत्र उपगोः इदम् औपगम् इति यद् उदाहरणं साक्षात् उदाहरणेन आरम्भः भवति। तस्य इदम् इति तत्र द्विपदं सूत्रं। तस्य इदम् इति द्विपदं सूत्रं। तस्य इदम् इत्यत्र किं भवति? शेषे तद्धिताः इत्यादि यथा पूर्वं तत्सर्वम् तत्र अधिकारः एतत् सर्वं भवति यथा पूर्वं यदा पूर्वोक्तप्रकारेण पुनः तत्र किं वक्तव्यं? तस्य इदमित्यर्थे किं भवति? तस्य इदमित्यर्थे पूर्वोक्तप्रकारेण उत्सर्गादयः अनादयः प्रत्ययः भवन्ति इत्यर्थः। विशेषतया तत्र किमपि वक्तव्यं नास्ति। तस्य इदं यदा वयं पश्यामः अत्र इदमित्यर्थे षष्ट्यन्तात् सूत्रार्थः मनोरमायाम् अस्ति। इदमित्यर्थे षष्ट्यन्तात् अनादयः साधारणप्रत्ययाः राष्ट्रावारे इत्यादि विशिष्टविहिताः घातयः च प्रत्ययाः यथा विहितं स्युः इत्यर्थः। उभयतापि भवति इत्यर्थः। अर्थात् सामान्यप्रत्ययाः अपि भवन्ति, अपवादप्रत्ययाः अपि भवन्ति इति आशयः तत्र तस्य इदम् इत्यर्थे। सूत्रार्थः बालमनोरमातः स्वीकर्तव्यः। इदमित्यर्थे षष्ठ्यन्तात् अनादयः साधारणप्रत्ययाः राष्ट्रावारे इत्यादि विशिष्य विहिताः घातयश्च प्रत्ययाः यथा विहितं स्युः इत्यर्थः। राष्ट्रावारपारिणः इत्यादि तत्र वयं दृष्टवन्तः। तादृश अपवादप्रत्ययाः अपि तत्र भवन्ति इत्यर्थः। उदाहरणं तत्र दत्तमस्ति। उपगोः इदम् इत्यर्थे औपगवम् इति शब्दः। उपगोः इदम् इत्यर्थे औपगवम् इति शब्दः। औपगवम् इति शब्दः। तत्र उपगु शब्दात् उपगोः इदम् इति स्पष्टम्। उपगु शब्दात् उपगौ इति रूपम् इत्यादिकं बहुवारम् आगतं। तर्हि अहम् इदानीं तस्य विवरणं न करोमि, अग्रे गच्छामः। उपगु अपत्यं तद् ओर्गुणः इति गुणः इत्यादिकं भवन्तः जानन्ति। वहेः तत्र वार्तिकत्रयमस्ति। वार्तिकत्रयं तत्र अग्रे भवति। प्रथमं वार्तिकमस्ति वहेस्तुरಣಿट् च इति एकं वार्तिकं। तत्र पुनः अग्नीधः शरणे रणभत्वं च इति एकं वार्तिकं। तदनन्तरं पुनः अपरमस्ति समिधा माधाने शेण्यण इति एकं वार्तिकम्। इति वार्तिकत्रयं तत्र अस्ति। तत्र प्रथमं वार्तिकमस्ति वहेः तुरಣಿट्। वहेः तुः तत्र किमस्ति? वहेः किम् एकनिमेषः तृ भवति न? तृ
तत्र त्रिन्न तृच्छ इति तु इति तृ वहेः तत्र तृ अस्ति वा वहेः तुरणिट् च इति अस्ति। एकनिमेषः तत्र उदाहरणं किमस्ति तुः इति तृन्तृचोः सामान्येन ग्रहणं वह धातोः विहितः यः तृप्रत्ययः तस्माद् अण् स्यात् तृप्रत्ययस्य इडागमस्तु तत्र अण् पूर्वेण सिद्ध इड् वित्यर्थम् अनुद्यते। अस्तु रैट् वहेः तुः इति तत्र उक्तमस्ति। तत्र तुः इति तस्य किं भवति तुः इत्युक्ते त्रिन् प्रत्ययः तृच् प्रत्ययः च त्रिन् प्रत्ययः तृच् प्रत्ययः इति तत्र तस्य आशयः। वहेः तृच् तृण्ण च तत्र किं भवति एतयोः तृच् त्रिन् प्रत्ययान्त वह धातु तृच् त्रिन् प्रत्ययान्तः तेभ्यः किं भवति तुः इति तृन् तृचोः सामान्यग्रहणं वह धातोः विहितः यः तृप्रत्ययः तस्माद् अण् स्यात् इट् च इट् आगमः अपि भवति। अणिट् इति उक्तम्। अणिट् इत्युक्ते अण् प्रत्ययः इट् आगमः च भवति इत्यर्थः। तत्र वह धातु कीदृश वह धातु तृन् प्रत्ययान्त वह धातु अथवा तृच् प्रत्ययान्त वह धातु ततः किं भवति तस्मात् सूत्रार्थं पश्यतु एकवारं पुनः वार्तिकस्य अर्थं पश्यतु तत्र दत्तमस्ति तुरिति तृन् तृचोः सामान्येन ग्रहणं वह धातोः विहितः यः तृप्रत्ययः तस्माद् अण् स्यात् तृप्रत्ययः तस्माद् अण् स्यात् तृप्रत्ययस्य इडागमश्च इट् इति आगमः अपि भवति तृप्रत्ययस्य इडागमः च भवति। तत्र अण् पूर्वेण सिद्धः इड् विध्यर्थम् अनुद्यते इति अर्थात् पूर्वमेव अण् तु उत्सर्गिकः अण् तु प्राप्नोति एव तथापि अत्र इड् विध्यर्थम् अनुद्यते इति इट् विधाननिमित्तं तस्य पुनः अत्र पुनः उक्तमस्ति इत्यर्थः। प्रक्रियां पश्यामः वयं तत्र कथं प्रक्रिया भवति इति पश्यतु एकवारं। यदा संवोढुः इदम् अथवा संवोढुः स्वं संवोढा नाम पतिः इत्यर्थः। संवोढा नाम पति तर्हि संवोढुः स्वं अर्थात् पत्युः संपत्ति इत्यर्थे संवह सम उपसर्गपूर्वक वह धातु संवह तृ ततः अण् प्रत्ययः संवह तृ अण् प्रत्ययः अण् प्रत्ययः संवह तृ अण् तृ इत्यस्य इडागमः भवति तृ इत्यस्य इडागमः भवति तर्हि संवह इट् इति पूर्वं भवति संवह इ तृ अ इति भवति संवह इ तृ अ तथा किं भवति आदिवृद्धिः अपि भवति तर्हि सम् इति साम् इति भवति तर्हि सांवहितृ अ तत्र यणादेशे सांवहित्र इति शब्दः भवति सांवहित्रम् इति आदिवृद्धिः अपि भवति अत्र अन्ते यणादेशः अपि भवति तृ इत्यस्य तृ प्लस् अ त्र आदि यणादेशः तर्हि सांवहित्र
सामहित्र इति भवति। रूपसिद्धि अभवत् सामहित्र तस्मात् सुप्रत्यय अमादेशे पूर्वरूपे किं भवति सामहित्रम् इति रूपं भवति। पुनः अग्रिमं तत्र अस्ति अग्नीथः शरणे रणभत्वं च इति अग्रिमं वार्तिकम्। अग्नीथः शरणे रणभत्वं च अग्निमिन्धे अग्नीत् इति तत्र अस्ति। तस्य विग्रहवाक्य तत्र वार्तिकं पश्यामः। तस्य तत्र अग्नीथ शरणे रणभत्वं चेति इति वार्तिकमिदं। तत्र शरणमित्यर्थे अग्नीत् शब्दात् षष्ट्यन्तात् अण् तस्मिन् परे भत्वं च वक्तव्यम् इत्यर्थः। तत्र किं भवति शरणम् इत्यर्थे अग्नीत् इति शब्दात् षष्ट्यन्तात् अण् प्रत्ययः भवति। तस्मिन् परे भत्वं च वक्तव्यं धसज्ञापि भवति इत्यर्थः। तत्र तस्य भत्वमपि भवति इति रण प्रत्ययः अपि भवति। रण प्रत्ययः अपि भवति। तत्र किं किं भवति अग्नीत् शब्दात् गृह इत्यर्थे अर्थात् शरणम् इत्यर्थे रण प्रत्ययः भवति इत्याशयः। रण प्रत्ययः भवति। अग्नि शब्दात् षष्ट्यन्तात् वस्तुतः अण् इति उक्तमस्ति। अण् नास्ति, षष्ट्यन्तात् रण स्यात्, रण स्यात् तत्र। भत्वं च भवति शरणं गृहम्। रण इति प्रत्ययः भवति। रण प्रत्ययः भवति। अनेन रण अस्ति खलु तत्र उक्तम्। रण प्रत्ययः भवति अत्र अग्नीत् शब्दात् रण प्रत्ययः। पश्यामः वयं तत्र प्रक्रियां पश्यामः। किञ्चिदेवम् एकं विचित्रम् एकं रूपमस्ति। एकैकम् अहं वदामि तदा। इदानीम् आग्निध्रम् इति तत्र अस्माभिः निष्पादनीयः शब्दः। आग्निध्रम् आग्निध्रम् इति शब्दः निष्पादनीयः। तत्र अग्निम् इन्धे इति अस्ति। अग्नीथ इति एक ऋत्विक् विशेषस्य किं भवति स्थानम् अस्ति। तद् एवं संज्ञा अस्ति। तस्मिन् विषये किञ्चित् विवरणं कर्तव्यमस्ति। कारणं तत्र एवमस्ति ऋत्विजः भवन्ति। यागेषु यागसम्पादनाय ऋत्विजः भवन्ति। एकैकस्य यागस्य 16 ऋत्विजः भवन्ति इति अस्ति। तद् किं भवति ऋग्वेदसम्बन्धी 4, यजुर्वेदसम्बन्धी 4, सामवेदिसम्बन्धः 4, अथर्ववेदसम्बन्धी 4। भवन्तः सामान्यतः एतत् श्रुतवन्तः स्युः। होता, अध्वर्यु, उद्गाता, ब्रह्मा इति 4 तु प्रसिद्धाः भवन्ति। परन्तु एवमेवम् अन्येपि 9 अन्येपि सन्ति। यदा ऋग्वेदे तु होता भवति, मैत्रावरुणः भवति, अच्छावाक् भवति, ग्रावस्तुत् भवति। एवं भिन्नभिन्ननाम्ना एकैकस्य वेदस्य आधारेण 4 एवं भवति। किं भवति ऋत्विजः भवन्ति।
तर्हि तथा ततः एवं तेषां नामानि भवन्ति तत्र। तर्हि एक एक तत्र एक ऋत्विग्विशेषः अस्ति, अग्नीध इति अस्ति। तत्र तत्र किमस्ति, तस्य स्थानम् अथवा यागसम्बन्धी विषयः संज्ञा इति अस्ति। अग्निम् इन्धे इति, अग्निम् इन्धे इत्यर्थे अग्नीत इति शब्दः, अग्निम् इन्धे इत्यर्थे अग्नीत इति शब्दः, तस्य स्थानम् इति। अग्निशब्दात् इन्ध धातु भवति क्विप्रत्ययान्तः शब्दः, तर्हि अग्नीथ ततः रन् प्रत्ययः भवति अनेन वार्तिकेन। अग्नि अग्नीथ इति शब्दात् रन् प्रत्ययः भवति, रन् प्रत्ययः भवति, तर्हि अग्नीध्र इति भवति, अग्नीध्र इति शब्दः भवति। रन् अस्ति, नित्यस्य आदिवृद्धिः भवति, अग्नीथ्रम् आग्नीथ्र इति रूपं भवति। तत्र भसप्ञा एतेन कारणेन विहितमस्ति, तत्र भसप्ञा कारणेन तत्र जस्त्वं न भवति ठकारस्य, अन्यथा अन्यथा ठकारस्य जस्त्वं भूत्वा दकारः भवितुम् अर्हति स्म। तर्हि तद् न भवतु इति कृत्वा तत्र फत्वं विहितं, भसप्ञा विहितमस्ति। तर्हि एवं अग्नीध्र आग्नीध्र सुप्रत्ययामादेशे आग्नीध्रम् इति रूपं भवति, आग्नीध्रम् इति रूपं भवति। तत्र तदेव तस्य स्थानम् आग्नीध्रम् इति। इदानीं भवन्तः पश्यतु, अग्निम् इन्धे इति अग्नीत, तस्य अग्नीतः अग्निरित्यस्य स्थानम् आग्नीध्रम् इति। तस्थास्य सोऽपि आग्नीध्रः, तस्मिन् स्थाने यः तिष्ठति तस्मिन् स्थाने, तत् स्थानविशेषः, यज्ञकुण्डस्य एकः कश्चन स्थानविशेषः, तस्मिन् स्थाने यः तिष्ठति सोऽपि अग्निध्रः, तस्य नामापि अग्निध्रः इति उच्यते इति। टेक्निकल् अस्ति, एतत् सर्वं पूर्णं वस्तुतः यागसम्बन्धी शब्दाः भवन्ति। तत्र भवतां कदाचित् पुस्तके विवरणं स्यात्, किञ्चित् भवन्तः पठन्तु। अग्रिमं वार्तिकं समिधामाधाने शेण्यन् इति। शेण्यन् इति एकः प्रत्ययः, शेण्यन् इति एकः प्रत्ययः। समिधाम् आधाने शेण्यन्, आधीयते अनेन इति आधानः मन्त्रः। आधानो मन्त्र इत्यर्थे षष्ठ्यन्तात् समित् शब्दात् शेण्यन् प्रत्ययः वाच्यः। एकः नवीनः प्रत्ययः आगतः अत्र, शेण्यन् इति नवीनः प्रत्ययः, यच्च प्रत्ययः पूर्वं न आगतं, शेण्यन् इति भवति। शेण्यन् शाकारः इति भवति तत्र। षत्वं तु ङीषर्थमित्याह, शेण्यन् शेण्यन् इति भवति। षकारः इति भवति, नकारः इति भवति। तर्हि किं भवति, तत्र सामिधेन्यः इति, अर्थात् अग्नौ यदा समिधा यदा हविरूपेण तत्र स्थापयति, तस्मिन् समये यः मन्त्रः उच्यते सः मन्त्रः समिधः आधीयन्ते अनेन इति विग्रहम्। समिधः आधीयन्ते अनेन इति।
अर्थे समिधः आधीयन्ते अनेन इत्यर्थे समित् शब्दात् शेण्यण इति प्रत्ययः। समिध शब्दात् शेण्यण। तर्हि समिध एन्य इति भवति। समिध एन्य शेण्यण मध्ये किं भवति? अण् इत्यस्य नकारस्य लोपः भवति, षकारस्य लोपः भवति, एन्य इति भवति। एन्य समिध एन्य आदिवृद्धि सामिध एन्य सामिधेन्य। महोदय सामिधेन्य महोदय सर तिथे तत्र षेण्य कथं भवति? श इति यदा तत्र भवति षकारः षकाराधारेण तत्र नकारः आगतः। तदेव कविता पृच्छति खलु? का पृच्छति? कविता पृच्छति। अस्तु, आमाम् तत्र एवम् अहं निश्चयं करोमि तदा अस्ति वा नास्ति इति। शेण्यण इति प्रत्ययः नकारः एव, परन्तु यदा षकार आधारेण नकारः भवति खलु, नकारस्य निमित्तं नाम षकारः। यदि षकारः इत् भवति तर्हि तत्रत्य नत्वमपि गच्छति, तर्हि किं भवति? नकारः भवति। नकारः भवति कारणं दशाभ्यां नोणसमानपदे इति अस्ति। यदि षकारः पूर्वम् अस्ति चेत् तत्र तेन कारणेन तत्र नकारः आगतः। तर्हि षकारलोपे सति तत्र एन्य इत्येव भवति। आम् तथैव अस्ति वा नास्ति इति अहं निश्चयं करोमि। आमाम् एन्य इति भवति। यदा षकारः प्रत्ययः शेण्येन अस्ति, परन्तु षकारलोपे एन्य इति नकारः भवति। तर्हि सामिधेन्यो मन्त्रः इति सामिधेनी ऋक् इति तत्र स्त्रीलिङ्गे तु षिद्गौरादिभ्यश्च इति तत्र ङीष् भवति। तर्हि सामिधेनी इति रूपं भवति। सामिधेन्यः मन्त्रः समिध एन्य इत्यर्थे सामिधेन्य भवति। सुप्रत्यये विसर्गे सामिधेन्यः। तदनन्तरं पुनः सामिधेनी सामिधेन्याङीषु भवति, सामिधेनी इति रूपं भवति। तत्र सामिधेन्य इ ङीष् यस्य इति च इति अकारस्य लोपः भवति। सामिधेन्य हलस्तद्धितस्य इति सूत्रं तत्र अस्ति। स्त्रीप्रत्ययप्रकरणे हलस्तद्धितस्य इति सूत्रेण तत्र यकारलोपः भवति। सामिधेन इ सामिधेनी इति रूपं भवति। सामिधेनी इति भवति। रथाद्यत् इति अग्रिमं सूत्रम्। रथाद्यत् रथात् यत् इति रथशब्दात् तस्य इदम् इत्यर्थे किं भवति? रथ्यम् इति भवति। रथ्यम् रथात् यत् रथ्यम्। रथशब्दात् यत् प्रत्ययः। कथं भवति?
रथशब्दादि यत् प्रत्यये रथ्यमिति किमपि नास्ति खलु तत्र किं वक्तव्यमस्ति इदानीं भवन्तः एव वक्तुं शक्नुवन्ति किं भवति तस्य रथात् रथाङ्गः इति वचनात् चक्रम् इति विशेष्यम् इति रथाङ्गम् इत्युक्ते कस्य कः अर्थः भवति तस्य रथाङ्गः रथं पश्यतु चक्रम् इति विशेष्यम् इति तस्य इदम् इत्येव रथस्य अङ्गम् इत्यर्थे रथशब्दादि यत् प्रत्ययः भवति इति रथ्यम् इत्युक्ते किं भवति रथस्य चक्रम् इति रथाङ्गः इति शब्दः भवति रथात् रथाङ्गः इति वचनात् चक्रम् इति रथाङ्गनामा इति एकः प्रयोगः अस्ति रथाङ्गनामा इति वदतु कोऽपि वक्तुं शक्नोति वा रथाङ्गनामा इत्युक्ते किमस्ति रथाङ्गनाम इत्युक्ते रथाङ्ग इत्युक्ते चक्र इत्यर्थः रथाङ्ग रथाङ्गनाम इति चक्रवागपक्षी इत्यर्थः रथाङ्गनाम नाम चक्रवागपक्षी अस्ति इत्यर्थः कालिदासस्य प्रयोगः अस्ति रघुवंशे यदा रथाङ्गनाम्नो इति तत्र एकः प्रयोगः अस्ति अस्तु तर्हि रथ्यम् इति रूपं भवति तत्र तत्र पुनः किमस्ति पत्रपूर्वाद् अन्य इति न सूत्रमस्ति पत्रपूर्वाद् अन्य इति सूत्रमस्ति पत्रपूर्वाद् अन्य पत्रपूर्वाद् अन्य इति सूत्रम् पत्रं वाहनं पत्रं वाहनं